उषतीव मातरः तस्मा अरङ्गमामवोजस्यक्षया जिन्मथ आपो जनयता चनः वेलायां शुभपुण्यतिथौ पुंसवना कर्मणः साङ्गता सिद्ध्यर्थं यथा सम्भवद्भिः काञ्चन दातुम् अहम् उत्सृजे अनेन स्वर्णदानेन पुंसवना कर्मणः साङ्गता सिद्धिरस्तु। ओम आधत्त पितरो गर्भं कुमारं पुष्करसृजं यथेह पुरुषो सत्। ओम शांति शांति शांति। पुनः पूर्वोच्चारित एवं ग्रह गुणगणं शेषणं विशिष्टायां वेलायां शुभपुण्यतिथौ पूर्वसङ्कल्पित प्रकारेण चौल उपनयन कर्मणः साङ्गता सिद्ध्यर्थम्। तदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। भूर्भुवस्वः गणपत्यादि आवाहित देवतेभ्यो नमो नमः। दुर्गामाधवाभ्यां नमः। ध्यायामि आवाहयामि सर्वोपचारान् समर्पयामि। पाशपाणे नमस्तुभ्यं पद्मिनी जीवनायक। यावत् पूजां करिष्यामि तावत् त्वं सुस्थिरो भव। घटस्थवरुणदेवताय नमः। सर्वोपचारान् समर्पयामि। पुण्याहं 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 एवमस्तु विज्ञापयेत गोब्राह्मणेभ्यः शुभं भवतु। ओम गौरी पद्मा सची मेधा सावित्री विजया जया देवसेना स्वाहा स्वधा मातरो लोकमातरः। धृतिपुष्टि तथा तुष्टि आत्मनः कुलदेवता गणेशेनाधिता घेता बुद्धो पूज्या षोडशः। षोडशमातृभ्यो नमः। सप्तशतमातृभ्यो नमः। वसोद्धाराभ्यो नमो नमः। सर्वोपचारार्थे नमस्कारान् समर्पयामि। नान्दी प्रार्थनं करिष्ये। देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्राद्धारम्भे गयां ध्यात्वा देवं गदाधरं स्वपितुं मनसा ध्यात्वा ततः श्राद्धं समाचरेत्। सत्यवसुसंज्ञकाः विश्वे देवाः नान्दिमुखाः प्रीयन्तां पितृपितामह प्रपितामहाः सपत्निकाः नान्दिमुखाः प्रीयन्तां मातामह प्रमातामह बुद्ध प्रमातामहाः नान्दिमुखाः प्रीयन्तां। गोत्रन्नो वर्धन्तां दातारः नः अभिवर्धन्तां वेदाः सन्तति एव च श्रद्धा च नो माभ्यगमत्। बहुदेयं च नो अस्तु अन्नन्नो बहु भवेदतिथिं च लभेमहि। यातिकाराश्च न सन्तो मात याति स्म गर्जन एताः सत्या आशिष सहितो सन्तेता एता सत्या आशीषः। नमः सूर्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमो नमः। आदित्यादिनवग्रहेभ्यो नमो नमः। सर्वोपचारार्थे नमस्कारान् समर्पयामि। पुंसवनकर्मणः साङ्गता सिद्ध्यर्थं पुंसवनकर्मणा अंगभूतं संदर्भा अखनन्त्वा निद्रस्वा त्वामोषधे सोमो राजा विद्वान् लक्ष्मादमुच्यत। ओम अपुंसुनाथे अपुंसुः पुरुषान् पुरुषस्परि देवानो रतनु सहस्रेण सतेन च। एभिर्गन्धम् अभिमन्त्र्य गर्भिण्याम् अंगे लेपयेत्। बहिशालारोपणं करिष्ये। ओम गणपतये नमः। गणपतिम् अत्रागच्छ। गणपतये नमः। गणपतिं बहिशालारोपणमने कमरे पावसपारी कंडूल स्तंभे अनंताय नमः। अनन्तम् आवाहयामि। अनन्तम् अत्रागच्छ। वासुक्ये नमः। वासुकिम् आवाहयामि। वासुकिम् अत्रागच्छ। तक्षकाय नमः। तक्षकम् आवाहयामि। तक्षक अत्रागच्छ। कर्कोटकाय नमः। कर्कोटकम् आवाहयामि। कर्कोटक अत्रागच्छ। शङ्खाय नमः। शङ्खम् आवाहयामि। शङ्खम् अत्रागच्छ। कुलिकाय नमः। कुलिकम् आवाहयामि। कुलिकम् अत्रागच्छ। पद्माय नमः। पद्मम् आवाहयामि। पद्मम् अत्रागच्छ। महापद्माय नमः। महापद्मम् आवाहयामि। महापद्मम् अत्रागच्छ। एतत् अष्टकुलनागेभ्यो नमो नमः। ध्यायामि आवाहयामि।
देखते नहीं, तो पड़े आपको देखा ओम ओम व्रीहयस्तमे जवास्तमे माशास्तमे तिलास्तमे दुर्गास्तमे कल्वास्तमे प्रियंगवस्तमे नवस्तमे नीबारास्तमे श्यामाकास्तमे गोधूमास्तमे मसुरास्तमे यज्ञेन कल्पन्तां पंगंधर्वा अकनस्वा बृहस्पतिः सिमुन्तनेन कर्मणः शान्तता सिद्ध्यर्थं सर्वकार्यस्थितार्थं यथा संभवद्भिः हिरण्यं दातुम् अहम् उत्सृजेत् स्वाहा इदं भुवः स्वाहा स्वाहा इदं स्वाहा भूर्भुवः स्वाहा स्वाहा नमः ओम भूर्भुवः स्वः भूर्भुवः स्वः इदमग्निवारुणभ्याम् इदं नमः नो अग्ने वरुणस्य विद्वान् देवस्य हेळो अभयासि शिष्टाः यदिष्टो वन्दितमः सोऽसुचानो विश्वाद्वेषांसि प्रमुमुग्धस्मत् स्वाहा इदम् अग्निवरुणाभ्याम् इदं नमः ओम सत्वन्नो अग्ने पमो भवोदीने दिष्टो अस्यावसुसौ जुष्टौ अवयक्ष्मनो वरुणं रराणो दीहि मृळिकं सोहो न एधि स्वाहा इदम् अग्निवरुणाभ्याम् इदं नमः ओम अयास्ताग्ने शनविसस्तिसा सप्तमिस्तमयासि अयानो जित्यं वहाचयानो धेहि भेषजगुं स्वाहा इदम् अग्ने इदं नमः एते शतं वरुणये सहस्रं यज्ञिया पासा विदता महान्तः एभिर्नो अद्य सवितोदविष्टुर्विश्वे मुञ्चन्तु मरुतस्वर्गाः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यः इदं नमः ओम उदुत्तमं वरुणपासमस्मदमागमं विमध्यमं सदाय अथा वयमादित्यौ व्रते इदमागयम् अतितये स्याम स्वाहा इदम् अग्निवरुणाभ्याम् इदं नमः